అందరికీ నమస్కారం. తదో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం చాగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం. తదో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం చాగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం. దైవతైశ్చ సమాగమ్య ద్రష్టుమప్యాగతోరణం ఉపాగమ్య బ్రవీద్రామం అగస్త్యో భగవాన్ ఋషిః. రామ రామ మహాబాహో శృణుగుహ్యం సనాతనం येन सर्वानरीन्वश्च समरे विजयिष्यसि. आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम्. सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्. रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्. सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः. एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो यमः सोमो यं वामपतिः. पितरो वसवः सद्या हस्तिनो मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः. आदित्य सविता सूर्य खगपूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः. हरिदस्वसहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनशम्भुः स्पष्टा मार्ताण्ड अंशुमान्. हिरण्यगर्भशिशिर तवनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्खशिशिरनाशनः. व्योमनादस्तमो वेदी ऋग्यजुस्सामपारगः घनवृष्टिरपामित्रो विन्ध्यवीदी प्लवङ्गमः. आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विशोरः तेज रक्तः सर्वभवोद्भवः. नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते. नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः. जयाय जयभद्राय हर्यस्वाय नमो नमः. नमो नमः सहस्रांशो आदित्याय नमो नमः. नम उग्राय वीराय सारंगाय नमो नमः. नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः. ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः. तमोज्ञाय हिमज्ञाय शत्रुघ्नाय मितात्मने कृतज्ञज्ञाय देवाय ज्योतिषां पतये नमः.
तप्तचामीकरावाय वह्नये विश्वकर्मणे नमस्तमो विघ्नाय रुचये लोकसाक्षिणे नासायत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षशेष गवस्थितिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदान्तक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मावत्कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषकस्तिन्नावसीदसि राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जस्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं तो वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यदागतम् एतदुक्त्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य स्वातु परं हर्षमवाप्तवान् श्रीराचन्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदे तस्य दृढोऽभवत् अदरविरवद निरीक्ष रामम् मुदितमनाः परमं प्रहृह्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्य गतो वचस्वरेति। ओम सूर्याय नमः, ओम दिवाकराय नमः।